आपणं प्रति गच्छामि। नमस्कारः महोदय। नमस्कारः महोदय। अहं प्रथमं के शाकानि सन्ति इति शृणोमि, वदतु महोदय। मम समीपे कारवेलः, पलाण्डुः, आलुकं, मरीचिका, भिण्डिः, वृन्ताकं, मूलकं, वार्धकी, कृष्णनिम्बम् इत्यादीनि शाकानि सन्ति। बहु शीघ्रम् आगच्छन्तु, बहु शीघ्रम् आगच्छन्तु। कारवेलं कति रूप्यकाणि महोदय? कारवेलं 500 रूप्यकाणि महोदय। आलुकं कति रूप्यकाणि महोदय? आलुकं 30 रूप्यकाणि महोदय। पलाण्डुः कति रूप्यकाणि महोदय? पलाण्डुः 500 रूप्यकाणि महोदय। मरीचिका कति रूप्यकाणि महोदय? मरीचिका 100 रूप्यकाणि महोदय। तावद् वा? आम् सत्यं भोः। मूलकं कति रूप्यकाणि महोदय? मूलकं 20 रूप्यकाणि महोदय। अस्तु तावद् वा। अस्तु वार्तकी कति रूप्यकाणि महोदय? वार्तकी 500 रूप्यकाणि महोदय। तावद् वा। अस्तु किलो भिण्डिं ददातु, किलो वृन्ताकं ददातु, किलो मरीचिका ददातु, अनन्तरं मम गणानां समापयितुं भोः। अस्तु तथैव करोमि। आगच्छन्तु भोः, आगच्छन्तु। मम सकाशे फलानि सन्ति भोः, विक्रयन्तु, विक्रयन्तु। भवतः समीपे के फलानि सन्ति भोः? कदलीफलं, दालिमाफलं, नारङ्गफलं, सेवफलम् इत्यादीनि सन्ति। प्रथमं द्वादश कदलीफलानि ददातु, अनन्तरं किलो दाडिमफलानि ददातु, अनन्तरं किलो द्राक्षफलानि ददातु। अस्तु तदेव करोमि। अनन्तरं मम गणानाम् अपि समापयतु भोः। अस्तु तदेव करोमि। धन्यवादाः।